श्री गुरुचरणं श्रीमन्नारायणीयं दशका 15 कपिल उपदेश वृत्तं मालिनी। मतिरिह गुणसक्ता बन्धकृत्तेष्वसक्ता त्वमृतकृदुपरुन्धे भक्तियोगस्तु सक्तिं महदनुगमलभ्या भक्तिरेवात्र साध्या कपिलतनुरिति त्वं देवहूत्यै न्यगादीः। प्रकृतिमहदहङ्काराश्च मात्राश्च भूतान् यपि हृदपि दशाक्षी पुरुषः पञ्चविंशः इति विदितविभागो मुच्यते सौ प्रकृत्याः कपिलतनुरिति त्वं देवहूत्यै न्यगादीः। प्रकृतिगतगुणौघैः नाज्यते पुरुषोऽयं यदि तु सजति तस्यां तद्गुणास्तं भजेरन् मदनुभजनतत्त्वालोचनैः साप्यपेयात् कपिलतनुरिति त्वं देवहूत्यै न्यगादीः। विमलमतिरुपातैरासनाद्यैर्मदङ्गं गरुडसमधिरूढं दिव्यभूषायुधाङ्गं रुचितुलिततमालं शीलयेतानुवेलं कपिलतनुरिति त्वं देवहूत्यै न्यगादीः। मम गुणगणलीला कर्णनैकीर्तनाद्यैः मयि सुरसरिदोग प्रख्यचित्तानुवृत्तिः भवति परमभक्ति साहि मृत्योर्विजेत्री कपिलतनुरिति त्वं देवहूत्यै न्यगादीः। अहह बहुलहिंसा सञ्चितार्थैर्कुटुम्बं प्रतिदिनमनुपुष्णन् श्रीजितो बाललाली विशतिः गृहसक्तो यातनामय्यभक्तः कपिलतनुरिति त्वं देवहूत्यै न्यगादीः। युवतिजठरकिन्नो जातबोधौप्यकाण्डे प्रसवगलितबोधपीडयो लङ्घ्य पुनरपि बत मुह्यत्येव तारुण्यकाले कपिलतनुरिति त्वं देवहूत्यै न्यगादीः। पितृसुरगणयाजी धार्मिको यो गृहस्थः स च निपतति काले दक्षिणाद्वोपगामी मयि निहितमकामं कर्मदूतक्पथार्थां कपिलतनुरिति त्वं देवहूत्यै न्यगादीः। इति सुविदितवेद्यां देवहे देवहूतिं कृतनुतिमनुगृह्य त्वं गतो योगिसङ्गैः विमलमतिरथासौ भक्तियोगेन मुक्ता त्वमपि जनहितार्थं वर्तसे प्रागुदीच्यां परम किमु बहुत्या त्वत्पदाम्भोजभक्तिं सकलभयविनेत्रीं सर्वकामोपनेत्रीं वदसि खलु दृढं त्वं तद्विधूयामयान्मे गुरुपवनपुरेश त्वय्युपाधस्त्वभक्तिं। सर्वत्र गोविन्दनामसङ्कीर्तनं गोविन्द गोविन्द।